शिवतमा शिवं बभूव देदुनः व्यायातमदयानो रुद्रमृणय रुद्र शिवातनोरघोरापविगाशिमे स्तनुभाषन्दमया गिरिशन्ताभिचाकशि यामि शङ्गिरिशन्तहस्तेऽपि वर्षस्तमे गिरित्रदाङ्गुरमायगुणे परिहन्दगद शिवेन वचसा त्वा गिरिशाश्चावधामसे सर्वविद्यगदयक्ष्मो समनासद अभ्यवोदुलत्ता प्रथमोदयान्यः असोयस्थाम्रो अरुणमुदपपेणैमहे असयो वसर्पदिनीलग्रीव विलोहितः दुस्तवारे अस्मन्निदेञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्वशीमदेवतेनां पतये नमो नमो बभ्यषाय विव्याधिनेन्न नाम पतये नमो नमो हरिकेशायोपवेतने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सोदाय हत्याय नाम पतये नमो नमः नमो हितास्तमतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वार्यस्मृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नवीताय धावत् सत्त्वनां पतये नमः सहमानाय व्याधनीनां पतये नमो नमः तगवाय निषङ्गने सेनानां पतये नमो नमो निषङ्गने शतिपद तस्कराणां पतये नमो नमो वञ्चत परिवञ्चने स्थायूनां पतये नमो नमो निचेरवे परचरायारण्येन पतये नमो नमः शुकावेभ्यो जगागंसभ्योमिष्टदां पतये नमो नमः सुमभ्यो नक्तञ्जलभ्यो प्रकृतानां पतये नमो नमः उष्णीशने गिरिचराय गुलञ्च पतये नमो नमः विषुमभ्यो धन्वानेभ्यश्च वो नमो नमः वाणेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छभ्यो निषेभ्यश्च वो नमो नमोऽस्यभ्यः विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो व्याधनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्त्रुगमहदेभ्यश्च वो नमो नमः गुत्सेभ्यो गुत्सपदेभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपदेभ्यश्च वो नमो नमः गणेभ्यो गणपदेभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः अर्धेभ्यश्च वो नमो नमः अर्धेभ्यो अर्धपदेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षेत्रेभ्यः संगहेतुभ्यश्च वो नमो नमः स्तक्षभ्यो अंधकारेभ्यश्च वो नमो नमः तुलारेभ्यः कर्मारे Shivashankara